अस्तु मङ्गलमाचरामः। ॐ विश्वानि देव सवितर्तुरितानि परासु वा यद्भद्रं तन्नासु वा वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रौत्रार्हन्ति च निर्विण्णैर्महर्षिभिर्हृदिमन्तोष्टुयमानोऽप्यगुणो बिभर्विजयितरान् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकाध्याय पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकृतृभ्यो नमर्षिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भगवद्भ्यः श्रोतृभ्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं तावत् वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र धातुस्वरप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य प्रथमः पाठः गतपाठः अस्माकं क्रमे प्रवृत्तः अभूत्। तत्र धातोः इति सूत्रं वयं पठितवन्तः। अस्य अर्थः दृष्टः। अन्तः उदात्तः स्यात् धातोः, नाम धातोः अन्तिमः यः स्वरः भवति तस्य उदात्तता भवति इति। ततः अस्माभिः गोपायतम् इति रूपम् अत्र साधितं। गुपूरक्षणे इति धातोः स्वार्थे तत्र गुपूधूपविच्छिपणिपनिभ्यः आयः इत्यनेन आयप्रत्ययः कृतः। अतः सनाद्यन्तः धातुः यः गोपाय इति लब्धः तस्य अन्त्यः यः यकारोत्तरवर्ती यकारः सः अत्र उदात्तः विहितः। ततः अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः, नाम अन्येषां तत्र अनुदात्तविधानं। किञ्च तत्र उदात्तादनुदात्तस्य स्वरितः इत्यनेन तत्र अ, तम् इत्यत्र विद्यमानः तकारोत्तरवर्तीयः अकारः सः स्वरितः समपद्यत, नाम जातः इति तत्र पठितम्। एवमेव उदाहरणान्तरमत्र अस्माभिः पठितम् असि सद्यः इति। अत्र धातुः यः अस् इति तत्र अकारस्य उदात्तता भवति, शेषनिघातः भवति। ततश्च उदात्तादनुदात्तस्य स्वरितः इत्यनेन असि इत्यस्य स्वरितविधानं चापि भवति इति एतावान् विषयः अस्माभिः पठितः। किञ्च स्वरविषयकं महत्त्वं, स्वरस्य प्रयोजनं गतपाठस्य उपोद्घाते अथवा अवतरणिकायाम् अस्माभिः उक्तम्। एषः विषयः गते पाठे पठितः। मन्ये गतं प्रवृत्तं पाठमादाय भवतां तत्र सर्वाः अपि स्पष्टताः प्राप्ताः स्युः। कश्चन प्रश्नः यदि वयं प्रष्टुं शक्नुमः, अन्यथा वयम् इदानीम् अस्माकं क्रमे द्वितीयं पाठं धातुस्वरप्रकरणस्य आरभामहे। तत्र अग्रिमं सूत्रम् अस्माभिः अभीष्टम् अस्ति यत् पठितुं तत् वर्तते अभ्यस्तानामादिः इति। अस्य सूत्रस्य पदच्छेदं यदि पश्यामः तर्हि अभ्यस्तानाम् इति अत्र प्रथमं पदं षष्ठ्यन्तं भवति, षष्ठीविभक्तेः। बहुवचनान्तं भवति आदिः इति, प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। आम्, प्रकृते तदेव कर्षात् त्वदौ घञोऽन्त उदात्तः इत्यतः उदात्तः इत्यनुवर्तते। अपि च इतः पूर्वम् अष्टाध्याय्यां तावत् एकं सूत्रं तास्यनुदात्तिं यदुपदेशाल्लसार्वधातुकम् अनुदात्तमन्योः इति सूत्रात् लसार्वधातुकम् इत्यनुवर्तते। अपि च स्वपादिहिंसामच्चिनटि इति यत् इतः पूर्वं प्राक्तनमेव सूत्रम् अत्रैव अस्माभिः पूर्वं दृष्टम्। स्वपादिहिंसामच्चिनटि इत्यतः अचि अनिटि एतत् पदद्वयम् अनुवर्तते। अपि च लसार्वधातुकमिति अनुवृत्त्या यल्लभ्यते तस्य विभक्तिविपरिणामः भवति। तत् प्रकृते सप्तम्यन्ततया विपरिणमय्य अनुवर्तते। अतः एवम् अनुवृत्तिपदानि मनसि कृत्य वयं पश्यामः यत् सूत्रस्य अर्थः यः लब्धः भवति सः एवम्। अनित्यजादौ लसार्वधातुके परे अभ्यस्तानाम् आदिः उदात्तः भवति इति तत्र उच्यते। तत्र लसार्वधातुकं यदस्ति तत् विशेष्यपदं भवति।
तस्य विशेषणमस्ति अनिट्यजादौ इति। हम्म। तत्र अनिटि अजादौ अनित्यजादौ इति अण अस्ति। नाम तादृशः लसा लस्य स्थाने आगतः सार्वधातुकसंज्ञकः। तत्र लसार्वधातुकम् इति यदनुवर्तते विभक्तिविपरिणामेन, तत्र लस्य सार्वधातुकं लसार्वधातुकं तस्मिन् लसार्वधातुके इति सप्तमी अस्ति। सप्तम्याः श्रवणेन तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषया परनिमित्तभूता एषा सप्तमी इति अत्र अवगन्तव्यम्। अतः तादृशः सार्वधातुकसंज्ञकः प्रत्ययः यः लस्य स्थाने आगतः भवति, तादृशे लसार्वधातुके परतः किञ्च सः लसार्वधातुकसंज्ञकः यः प्रत्ययः सः अजादिरपेक्षितः इत्यस्ति। अजादि किञ्च अजादिष्वपि इड्भिन्नः सः अपेक्षितः, इट् नापेक्षितः, अनिडपेक्षितः इत्यस्ति। अतः तादृशे लसार्वधातुके प्रत्यये परतः अभ्यस्तानां नाम अभ्यस्तसंज्ञकानां, तत्र पूर्वम् अस्माभिः द्वित्वप्रकरणे तावत् षष्ठे अध्याये अभ्यस्तसंज्ञार्थं कानिचन सूत्राणि पठितानि। तत्र एकं सूत्रम् उभे अभ्यस्तम् इति पठितं भवति। नाम यस्य द्वित्वं क्रियते धातोः तत् तर्हि तत् द्वित्वसमुदायस्य नाम द्वित्वे द्वौ भवतः खलु, प्रथमः एकः द्वितीयः एकः, अतः तयोः द्वयोरपि प्रथमद्वितीययोः तत्र उभयोः अपि सम्मिलितयोः नाम भवति अभ्यस्तम् इति। अतः तत्र ये यः कोऽपि अभ्यस्तः वर्तते अथवा ये केऽपि अभ्यस्ताः सन्ति तेषाम् अभ्यस्तानाम्, अथवा यानि कान्यपि अभ्यस्तानि सन्ति, अभ्यस्तं वस्तुतः नपुंसकलिङ्गे व्यवहृतमस्ति सूत्रकारेण उभे अभ्यस्तम् इत्युक्तत्वात्। अतः तानि यानि कानिचन अपि अभ्यस्तानि सन्ति तेषाम् अभ्यस्तानां यः आदिः वर्तते, प्रथमः यः अच् वर्तते, सः उदात्तः भवति इति सूत्रस्य अयम् अर्थो भवति। एषः अर्थः इतोपि पूर्णतया स्पष्टतां यास्यति यदा वयम् उदाहरणे क्वचित् अस्य सूत्रार्थस्य प्रवृत्तिं करिष्यामः। अतः उदाहरणमेकं पश्यामः। उदाहरणे अस्य एप्लिकेशन् समन्वयनं कुर्मः। तर्हि तत्र वेदमन्त्रांशः वर्तते ये ददति प्रिया वसु इति अस्ति। प्रकृते ददति इति यत् क्रियापदं दृश्यमानं वर्तते, अस्माकीनः विचारः तत्रैव अस्ति। अतः तत्र ददति इत्यत्र दा धातुः भवति, वयं जानीमः। एषः दा धातुः जुहोत्यादिगणीयः भवति। अतः अस्मात् लट् भवति। पुनः प्रथमपुरुषस्य बहुवचनविवक्षायां बहुवचनस्य एतद् रूपं भवति। ददाति दत्तः ददति एवं रूपाणि भवन्ति, तत्र ददन्ति इति तु न भवति। अतः झि प्रत्ययः आयाति, ततः शप् अपि आयाति, परन्तु जुहोत्यादिभ्यः श्लुः इत्युक्तत्वात् शपः श्लुः अर्थात् अदर्शनं भवति। ततः श्लौ इत्यनेन धातोः द्वित्वं भवति, दादाति इति भवति। ह्रस्वः इत्यनेन अभ्यासस्य ह्रस्वः भवति, ददाति इति भवति। ततः तत्र द दा नाम द्वित्वं कृतमस्ति अत्र द दा अथवा दादा इत्यनयोः इति द्वित्वं जातं वर्तते। अतः अनयोः द्वयोः सम्मिलितयोः अभ्यस्तसंज्ञा भवति। अभ्यस्तसंज्ञायाः फलं बहुविधं पूर्वम् अस्माभिः श्रुतमेव अस्ति। यथा अदभ्यस्तात् इत्यनेन हा ती तु पश्चात् आगमिष्यति, एतावता झि एव अस्ति खलु। अदभ्यस्तात् इत्यनेन झस्य अदा अत् इति आदेशः क्रियते। अतः दा द दा अत् इ द दा अति इति जायते। द दा अति इति स्थिते ततः श्नाभ्यस्तयोरातः इति सूत्रेण आकारस्य लोपः भवति। धातोः आकारस्य लोपः भवति। द अति मेलनेन ददति इति रूपम् अत्र सिद्धं भवति। तर्हि अत्र पश्यन्तु, दद् अति इति स्थिते दद् अति दद् अति दा आसीत् खलु, आकारस्य तु लोपः कृतः अस्माभिः श्नाभ्यस्तयोरातः इत्यनेन। अतः दद् अति इत्येवं स्थिते तत्र
अति यः अस्ति सः लसारधातुकसंज्ञकः प्रत्ययः वर्तते। नाम लस्य स्थाने तिंशित् सार्वधातुकमित्युक्तत्वात् झि इति यः प्रत्ययः आगतः अस्ति सः सार्वधातुकसंज्ञकः अस्ति। तस्य स्थाने अत आदेशं कृत्वा अति इति यद् लब्धं वर्तते तस्यापि स्थानिपदभावेन लसारधातुकत्वम् अस्त्येव। अतः अपि च अनिडपि अस्ति। अति अति इति एतस्य आरम्भे यः कोऽपि इट् नास्ति। अजादिस्तु अस्ति एव, अनिडपि अस्ति, लसार्धधातुकमपि अस्ति। अतः एतादृशे अनिट्यजादौ लसार्वधातुके प्रत्यये परतः तत्र अभ्यस्तसंज्ञकः अस्ति यः भागः दद् इति, आ, तस्य अपि यः आदिः वर्तते, दद दद इत्यनयोः आदिः वर्तते, एषः प्रथमः द। हम्म, तस्य प्रकृते उदात्तता भवति। सम्यक्। ततः सः उदात्तः यदा भवति ततः एतत् किमित्युच्यते, आ, अनुदात्तं पदमेकवर्जम् इत्यनेन अनुदात्तस्वरः भवति। उदात्तादनुदात्तस्य स्वरितः इत्यनेन पुनः अपरः यः द इति अस्ति तस्य तत्र अनुदात्तता भवति। ततः यद्यपि अनुदात्तं पदमेकवर्जम् इत्यनेन ति इत्यत्र विद्यमानः यः इकारः अस्ति सः अपि अनुदात्तः भवति, परन्तु प्रकृते तत्र प्रचयः जायते, नाम एकश्रुतिः जायते। प्रचयः अपि काचित् व्यवस्था वर्तते, एकश्रुतिः अपि काचित् व्यवस्था वर्तते। एकश्रुतिर्नाम त्रैस्वर्यम् इति भवति। अस्तु, यदि त्रैस्वर्यम् अत्रत्यः विषयः नास्ति, एतेन सूत्रेण तु यावत् कार्यं क्रियते तावत् कार्यं मया भवतां पुरतः प्रदर्शितमेव। ददति इत्यत्र दद इति यावान् भागः अस्ति अभ्यस्तसंज्ञकः तस्यापि यः आदिः वर्तते, नाम प्रथमः यः दकारः तदुत्तरवर्ती यः अकारः, तस्य अकारस्य अत्र उदात्तविधानम् एतेन सूत्रेण भवति इति भावः इत्यस्ति अस्मिन् सूत्रे अस्य तत्र नाम सूत्रार्थस्य सङ्गतिः। हा, एषः विषयः अवगतः वा मान्यः? प्रथमे उदाहरणे सूत्रार्थस्य सङ्गतिः अवगता वा? ये ददति इत्यत्र, ये ददति क्रियावसु इत्यत्र। आम् मया अवगतं, आम्। परन्तु तत्र किं नाम यदि अधुना भवत्याः शब्दः दूरात् श्रूयते महोदय, समीपात् वदतु। मैक् अधुना अधुना सम्यक् वा? आम्, अधुना सम्यक् अस्ति, उच्यताम्। किं नाम तत्र यत् ददति इत्यत्र भवद्भिः एकश्रुतेः उपमा आसीत्, आम्। तद्विषये पाठ्यक्रमे किञ्चित् लिख्यते, अतः यदि शक्यते चेत् कृपया विवरणं कुर्वन्तु इति। तत्र इति। यदि अधुना न शक्यते चेत् परं कदाचित् एवं वाय्स् मेसेज् स्थाप्यते चेत् अलं भवति तदहं पठिष्यामि। वदामि, सामान्यतया वदामि। एकश्रुतिः का भवति इति कदाचित् तत्र अ, वैदिकाः ये भवन्ति, नाम पारम्परिकाः ये भवन्ति, ये तावत् तत्र नाम किमित्युच्यते, वेदमन्त्राणाम् उच्चारणं श्रुतिपरम्परया प्राप्तवन्तः भवन्ति। एवं रीत्या तत्र वेदशाखा वा भवतु, कृष्णयजुर्वेदीया वा शाखा भवतु, तत्र पदस्य अन्तिमे स्वरे तत्र सः न उदात्तः भवति, न च अनुदात्तः भवति, न च स्वरितः एव भवति। त्रयाणामपि तत्र मिश्रणम् इव भवति। त्रयाणामपि एकेनैव केनचन मध्यस्थेन स्वरेण अथवा एकेनैव स्वरेण त्रयाणामपि तत्र उच्चारणं कृतमिव भवति। तस्य उच्चारणप्रकारः अपि तत्तत् शाखायां भिन्नः भिन्नः भवति। यथा ति इत्यत्र, ददति इत्यत्र ति इत्यत्र अस्ति, तत् त्रैस्वर्यं नाम एकश्रुतिः, त्रैस्वर्यम् एकश्रुतिः प्रचयः, एते सर्वेपि पर्यायशब्दाः एव भवन्ति। नाम तत्र विशेष न सः उदात्तः अस्ति, न च अनुदात्तः अस्ति, न च स्वरितः वर्तते, त्रयः अपि तत्र भवन्ति, परन्तु तस्य उच्चारणं न तु उदात्तवत् भवति, न च अनुदात्तवत् भवति, न च स्वरितवत् भवति, परम्परया लब्धा सः तद् उच्चारणं भवति। अपि च हस्तस्वरेण तस्य परम्परया प्रचयस्य अथवा त्रैस्वर्यस्य अथवा एकश्रुतेः प्रदर्शनं क्रियते इति अस्ति। तत्र एकश्रुतिविषये
पाणिनिना अपि प्रयोगाः कृताः वर्तन्ते, यथा न निर्देशः कुत्रचित् कृताः सन्ति, यथा अत्र पश्यन्तु, एकश्रुतिदूरात् सम्बुद्धौ, एतदपि तादृशमेव। पश्यन्तु, त्रैस्वर्ये पदानां प्राप्ते दूरात् सम्बुद्धौ ऐकश्रुत्यं विधीयते। एका श्रुतिर्यस्य तदिदम् एकश्रुतिवाक्यं भवति। दूरात् सम्बोधनादिष्वपि एतद् भवति। अन्यत्र विषयेषु अपि एषा एकश्रुतिः भवति। यथा यज्ञकर्मण्यजपन्यूखसामसो त्रैस्वर्येण वेदे मन्त्राः पठ्यन्ते, तेषां यज्ञक्रियायामपि तथैव प्रयोगे प्राप्त एकश्रुतिर्विधीयते। नाम एवमेव रीत्या जप न्यूङ् सामानि वर्जयित्वा यज्ञकर्मणि मन्त्राणाम् एकश्रुति, नाम तत्र विद्यमानः यः स्वरः स्वरविशेषः भवति तस्य तत्र त्रैस्वर्यं नाम प्रचयः अथवा एकश्रुतिः, नाम सः विशेषेण एकः एव स्वरः न भवति, त्रयाणामपि स्वराणाम् एकं मिश्रणमेव भवति। परन्तु तत् किमित्युच्यते, अ, परम्परया एव ज्ञातुं शक्नुमः। यदा वयम् अस्माकं शाखासम्बद्धाः ये वैदिकाः विद्वांसः सन्ति, तेषां वैदिकानां विदुषां सान्निध्ये उपविश्य क्रमेण मन्त्रोपदेशं यदा स्वीकुर्मः, तदा तत्र ते वदन्ति अत्र एकश्रुतिः वर्तते, अपि च तस्य प्रकारमपि कथं तद् उच्चारणमिति प्रकारमपि ते बोधयन्ति। पाणिनिना तस्य अन्वाख्यानं तस्यापि कृतं वर्तते। अतः एकश्रुतेः प्रकरणमेव वर्तते अष्टाध्याय्यां। तद् किञ्चित् तस्य इतोपि सूक्ष्मतया अवगमनाय तदेव परम्परया वैदिकविद्वांसाः तत्रापि तत्तत् शाखासम्बद्धाः वैदिकविद्वांसाः तत्र आश्रयणीयाः भवन्ति। शब्दैस्तु इत्थमहं वदन्नेव अस्मि, नाम अत्र ददति इत्यत्र यः इकारः अस्ति, अत्र त्रैस्वर्यं नाम त्रयाणामपि स्वराणाम् अत्र भावः अथवा सम्मिश्रणं भवति। परन्तु तदेव पुनः पुनः ततः एतदेव वदामि, साक्षात् उदात्तवत् उच्चारणं भवति इत्यपि न, अनुदात्तवत् उच्चारणं भवति इत्यपि न, स्वरितवत् उच्चारणं भवति इत्यपि न, परन्तु त्रयाणामपि स्वराणाम् अत्र मिश्रणं, तत् मिश्रणं तत्तत् शाखावद्भिः विद्वद्भिः भिन्नभिन्नप्रकारेण उच्चार्यते, निर्दिश्यते, पाठ्यते च महोदय। एवं खलु? काचित् कल्पना आगता बुद्धौ अथवा भ्रमाय अभूत्? न न महोदय, मया सम्यक् अवगतमस्ति। सम्यक्, अस्तु। तर्हि अग्रे पश्यन्तु, अग्रे किम्, अग्रे कश्चन विशेषः अत्र उच्यमानः वर्तते। परत्वात् चित्स्वरमयं बाधते इत्यस्ति। दधाना इन्द्रे इत्यस्ति। नाम तत्र एषः अ, यः आदिरुदात्ता आदिरुदात्तः अस्माभिः आरब्धः वर्तते, एतेन सूत्रेण आदिरुदात्तविधानम्, आदेः उदात्तविधानम् अस्माभिः पठ्यमानं वर्तते। तदिदं विधानम् अथवा अयम् आदिरुदात्तः अष्टाध्याय्यां परतः भवति। कस्मात्? चित्स्वरात्। चित्स्वरः कः? चित्स्वरः भवति अन्तोदात्तस्वरः। यथा तत्र तदर्थमेकं सूत्रमेव वर्तते, चितः। अत्र पश्यन्तु, चितः, पश्यन्तु, चितः अन्तः उदात्तः भवति, च इति यस्य सः चित्। अतः चित् प्रत्ययः यत्र भवति तादृशसन्दर्भे तस्य चित् प्रत्ययस्य अन्तिमः उदात्तः भवति, तस्य अर्थः। तर्हि अस्य चितः इत्यस्यापि बाधं कृत्वा प्रवर्तते एतत् किम्, अनुदात्ते च चितः इत्यत्र इति कुत्र वर्तते पश्यन्तु, आ, आ, 63 सूत्रं वर्तते। वयं यत् सूत्रं पठन्तः स्मः तत्तु 90 सूत्रं वर्तते। अत्र पश्यन्तु, अत्र अनुदात्ते च इति। अतः परत्वात् एतत् अनुदात्ते च इति सूत्रं, चितः इत्यस्य यदि प्राप्तिः कुत्रचित् जाता भवति तर्हि तत्र चित्स्वरम् अन्तोदात्तं न प्रवर्तयति, परन्तु तस्य बाधं कृत्वा
इदमेव तत्र प्रवर्तते अभ्यस्तानाम् आदिः। तर्हि तत् किं स्थलं तत् प्रदर्शयति, किं प्रदर्शयति? दधाना इन्द्रे इति। तर्हि दधाना इन्द्रे इत्यत्र विचारः करणीयः, ततः विषयः स्पष्टः भवति। दधाना इति प्रकृते डुधाय धारणपोषणयोः इति धातुः भवति। धा धातोः लट् विधीयते, पुनः वर्तमाने लट् इत्यनेन विहितस्य लटः स्थाने लटः चावत् प्रथमासमानाधिकरण इत्यनेन शानचिति प्रत्ययः भवति। शानचिति यः प्रत्ययः, सः प्रत्ययः चित् भवति। चकारस्य तत्र इत्संज्ञा भवति हलन्त्यम् इत्यनेन। शा शकारस्यापि इत्संज्ञा भवति, षिदपि अस्ति सः प्रत्ययः, आन इति अवशिष्यते। ततः धा आन इति स्थिते विकरणप्रत्ययः शप् आयाति, तस्य श्लुः भवति, यतः तत्र रुधाय धारणपोषणम् इति धातुरपि जौहोत्यादिकः इति कारणतः। ततः श्लौ इत्यनेन धातोः द्वित्वं भवति। धा धा आन, ततः अभ्यासस्य ह्रस्वः ध धा आन। ततः अभ्यासे चर्च द धा आन, दधा आन दधान इति भवति। ततः टापि सति दधाना इति सिद्ध्यति। अत्र दधा आन इति स्थिते अन्यदपि भवति। श्नाभ्यस्तयोरातः इत्यनेन धा इत्यस्य आकारस्य लोपः अपि भवति। अतः दध आन दधान इति जायते। ततः टापि सति दधाना इति रूपं सिद्धं भवति। तर्हि प्रकृते यः आन इति अस्ति, नाम शानचः अवशिष्टः यः आन इति अस्ति, सः आन अनिट् अनिडपि अस्ति, अजादिस्तु अस्ति एव, किञ्च लसार्वधातुकम् अस्ति। लकारस्य स्थाने आगतं सार्वधातुकं वर्तते, तिङ्क्षित् सार्वधातुकं, शित्वा तस्यापि सार्वधातुकसंज्ञा वर्तते। अतः प्रकृते अभ्यस्तः यः भागः दध् इति, उभे अभ्यस्तम् इत्युक्तत्वात्, तेन द इति नाम अभ्यस्तानाम् अस्य अभ्यस्तस्य यः आदिः अस्ति द इति, दकारोत्तरवर्ती यः अकारः, तस्य उदात्तता विधीयते। उदात्तः यदा भवति ततः तत्र अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः भवति, नाम अन्ये स्वराः अनुदात्ताः सम्पद्यन्ते। ततः उदात्तादनुदात्तस्य स्वरितः इत्यनेन धकारोत्तरवर्तीयः आकारः, तस्य स्वरितत्व विधानं भवति। ततः एकश्रुतिः जायते ना इत्यस्य। एकक्षणम् एकक्षणम् दध न न न एकश्रुति न, तद् अनुदात्तमेव अस्ति। अत्र अनुदात्तस्य चिह्नम् अस्ति, नकारोत्तरवर्ती आकारः। प्रथमः अनुदात्तः धकारोत्तरवर्ती यः आकारः, तस्य उदात्तादनुदात्तस्य स्वरित इत्यनेन स्वरितविधानं क्रियते। यतः अस्माभिः दकारोत्तरवर्ती यः अकारः अस्ति सः उदात्तः विहितः वर्तते, केन? अभ्यस्तानामादिः इत्यनेन। प्रकृते किं भवति? प्रकृते दधाना इत्यत्र चितः इति सद्येव यत् सूत्रं पठितं, तेन अन्तोदात्तता प्राप्यमाणा अस्ति। यदि अन्तोदात्तता स्यात् तर्हि किं भविष्यति? नकारोत्तरवर्ती आकारः अनुदात्तः न भविष्यति, उदात्तः भविष्यति। अस्य उदात्तत्वात् अनुदात्तं पदमेकवर्जमित्यनेन अन्ये ये स्वराः, यथा दकारोत्तरवर्ती अकारः, धकारोत्तरवर्तीश्च धकारोत्तरवर्ती च आकारः, एतौ द्वावपि तत्र अनुदात्तौ स्याताम्, अनिष्टता स्यात्। अतः चितः इत्यनेन प्राप्ता अन्तोदात्तता, अथवा प्राप्तः यः अन्तोदात्तः, सः अन्तोदात्तः प्रकृतेन अभ्यस्तानामादिः इत्यनेन परत्वात् बाध्यते। अतः चित्स्वरः कः? अन्तोदात्तः, तस्य तं चित्स्वरम् अयं बाधते। अयं नाम एषः आदिरुदात्तः, अथवा इदम् अभ्यस्तानामादि इति सूत्रं प्रबाध्य प्रवर्तते। अतः दधाना इन्द्रे इत्यत्र दधाना इति प्रयोगे अभीष्टा स्वरव्यवस्था लभ्यते इति भावः। अवगतं वा भगिन्यः? अवगतं महोदय। अस्तु, अवगतं महोदय। सम्यक्, अस्तु, उत्तमम्। तर्हि अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं वर्तते अनुदात्ते च इति।
हम्म। अनुदात्ते इति सप्तमीविभक्तेः एकवचनान्तं वर्तते। अपि च इति अव्ययपदं भवति। अत्र कश्चन अस्ति विशेषः विग्रहे। अनुदात्ते नाम एतद् अनुदात्तं नाम नीचैरनुदात्तः इति उच्यते खलु। उच्चैरुदात्तः नीचैरनुदात्तः तस्मिन् अनुदात्ते तादृशः अनुदात्तः एषः नास्ति। तादृशः अपि भवति परन्तु तादृशः एव अस्ति इति नास्ति। अत्र बहुव्रीहिः आश्रीयते। अविद्यमानः उदात्तः यस्य सः अनुदात्तः। यथा अविद्यमानः पुत्रः यस्य सः अपुत्रः। तत्र बहुव्रीहौ एकं वार्तिकमस्ति। नयोस्त्यर्थानां वाच्यो वाच्योत्तरपदलोपः। नयः परतः अस्त्यर्थकाः ये शब्दाः सन्ति तेषां लोपः भवति। बहुव्रीहिश्च समासः भवति। यथा अविद्यमानः पुत्रः इति अस्ति खलु। तत्र पूर्वपदे अविद्यमानः इत्यत्र नयः परतः यत् पदम् अस्ति नञ् कः तत्र अरूपेण श्रूयमाणः अस्ति तत्र नञ् तस्य नकारस्य लोपः भवति। विद्यमान इति एतावतः भागस्य तत्र लोपः भवति। अतः अपुत्रः इति रूपं सिद्धं भवति। विकल्पेन तद्भवति अविद्यमानपुत्रः इत्यपि भवति अपुत्रः इत्यपि भवति। अनुदात्ते इत्यत्र प्रकृते नीचैरनुदात्तः इति ताल्वादिषु भागेषु स्थानेषु अधोभागे निष्पन्नः अचो अनुदात्तः स्यात् इति एतदर्थं काचित् कश्चन संज्ञाशब्दः अनुदात्तः इति यः उक्तः सः नास्ति अत्र। अत्र तु बहुव्रीहि समासेन विग्रहः क्रियते। अविद्यमानः उदात्तः यस्य सः अनुदात्तः तस्मिन् अनुदात्ते इत्यस्ति। न लोपो नयः इत्यनेन नुडागमः भवति। अतः अनु इत्यत्र न इति श्रूयते। अनुदात्ते च सम्यक्। किमर्थम् एषः अत्र विग्रहः क्रियते? बहुव्रीहिः कुतः आश्रीयते? कुतः अत्र नीचैरनुदात्तः इत्यत्र यः अनुदात्तः उक्तः स एव अनुदात्तः अत्र कुतः न स्वीक्रियते? तस्मिन् विषये प्रत्युदाहरणे चर्चा भविष्यति। प्रत्युदाहरणे चर्चा एकक्षणम्। हाँ एकक्षणम्। दाशुषे अरे अत्र प्रत्युदाहरणमेव न दत्तमस्ति। परन्तु प्रत्युदाहरणम् अन्यत्र पाठेषु दृश्यते। भवतु पश्यामः पश्यामः काशिकायां कदाचित् स्यात्। हाँ तर्हि सद्य सूत्रार्थं प्रति गच्छामः। तदर्थमत्र अन्यत् किं किम् अनुवर्तते इत्यपि पश्यामः। प्रकृते तदेव तास्यनुदात्तेङ्गितुपदेशः लसार्वधातुकमन्यः इति सूत्रतः लसार्वधातुकमित्यनुवर्तते। कर्षात्ततो घञोऽन्तुदात्त इत्यतः उदात्तः इत्यनुवर्तते। अभ्यस्तानादिः इत्यतः एतत् समग्रमपि सूत्रम् अनुवर्तते। ततः सूत्रार्थः अवलोक्यताम्। सूत्रार्थः अविद्यमानोदात्ते पश्यन्तु। अविद्यमानः उदात्तः यस्य सः अविद्यमानोदात्तः। यथा अविद्यमानः पुत्रः यस्य सः अपुत्रः। तदेव अत्र उत्तरपदलोपः भवति। नयोस्त्यर्थानां वाच्यवाचोत्तरपदलोपः इति मया वार्तिकं स्मारितमेव। अतः एवमत्र विशिष्टः विग्रहः अस्ति। किमर्थम् एवं विशिष्टः विग्रहः क्रियते तदर्थं तु एकं प्रत्युदाहरणं काशिकातः स्वीकृत्य अवगमिष्यामः। अस्तु। अविद्यमानोदात्ते लसार्वधातुके परे हम्म, हा तर्हि लसार्वधातुकसंज्ञकः परतः अपेक्षितः नाम लस्य स्थाने आगतः सार्वधातुकसंज्ञकः सः स्यात्। अपि च सः तत् लसार्वधातुकसंज्ञकं यद् वर्तते अथवा लसार्वधातुकसंज्ञकः यः कोऽपि वर्तते परतः प्रत्ययः सः अविद्यमानोदात्तः स्यात्। नाम तस्मिन् उदात्तस्वरः न स्यात् कश्चन। सम्यक्। तदा किं भवति? अभ्यस्त
तादृशे सार्वधातुके अभ्यस्तानां नाम अभ्यस्तसंज्ञकाः ये सन्ति तेषाम् आदिः यः अस्ति स्वरः सः उदात्तः भवति इति एतस्य अर्थो भवति इत्यस्ति। समीचीनम् उदाहरणमस्ति। दधासि रत्नं द्रविणं च दाशुषे इत्यस्ति। प्रकृते दधासि इत्यत्र अस्ति विचारः। दधासि इत्यत्र रूपसिद्धिः तु मन्ये भवद्भिः ज्ञायेत एव। वृधाय धारणपोषणयोः तदेव जौहोत्यादिकः धातुः, जुहोत्यादिगणीयः धातुः। धा एतस्मात् लट्, पुनः लटः तत्र मध्यमपुरुषस्य एकवचनविवक्षायां सिप् इति भवति। ततश्च तत्र सिपः सि इति अवशिष्यते। एषः यः सिप् अस्ति खलु मान्यः, एषः पित् अस्ति। पित्वात् तत्र अनुदात्तौ सुप्पितौ इत्यनेन अनुदात्तता अपि अस्य वर्तते। ततः धा सि इति स्थिते शप् शपः श्लुः द्वित्वं भवति अभ्यासकार्यादिकं कृत्वा दधासि इति जायते। पुनः दधासि इति रूपं वयं साधयामः। अत्र पश्यन्तु। हा, अविद्यमानो दात्तः लसार्वधातुकसंज्ञकः नाम लस्य स्थाने आगतः सार्वधातुकसंज्ञकः कः सि इति अस्ति। एषः अविद्यमानो दात्तः वर्तते। कथं? यतोहि सिप् पित् अस्ति। पित्वात् अस्य अनुदात्तता विहिता अस्ति खलु। येन अनुदात्तौ सुप्पितौ तत्सूत्रं पूर्वं पठितं भवति। प्रत्ययः परश्च आद्युदात्तश्च अनुदात्तौ सुप्पितौ एवं सूत्रक्रमः अस्ति खलु। अतः प्रकृते यः एषः सि इति अस्ति सः अनुदात्तः अस्ति। अतः तत्र अभ्यस्तात् परतः नाम यद् परतः यन्निमित्तम् अपेक्षितं तल्लभ्यमानमेव अस्ति। अतः अस्य दधा इति अभ्यस्तसंज्ञकस्य यः आदिः वर्तते दकारोत्तरवर्ती अकारः तस्य तत्र उदात्तता भवति। तस्मात् किं भवति? अनुदात्तं पदमेकवर्जम् इत्यनेन धा इत्यत्र आकारः अनुदात्तः भवति। सि इत्यत्र इकारः अपि अनुदात्तः भवति इति अस्ति विषयः। अवगतं वा मान्यः? आं महोदय अवगतम्। परन्तु किमर्थं तत्र यः तत्र अनुदात्तः तत्र तस्य अनुदात्तसंज्ञा किमर्थं न गृह्यते इति न अवगतं हा, तत्र। तदेव तदर्थं अहं चिन्तयामि काशिकायां प्रत्युदाहरणं भवति। पश्यतु, यतोहि सः विषयः प्रत्युदाहरणेन स्पष्टता नियते। मया काक्षिकावलोकिता, परन्तु तत्र अनुदात्त इति बहुव्रीहि निर्देशो लोपयणादेशार्थः इति उक्तम् अस्ति। अनुदात्ते बहुनिर्णयः लोपेण देशार्थः मा हि स्मा दधात्। अस्तु, तर्हि प्रकृते एकक्षणं सिद्धान्तकौमुद्यां प्रत्युदाहरणं नास्ति। एकः अन्यः पाठः सिद्धान्तकौमुद्याः अस्ति। तत्र प्रत्युदाहरणं प्रदत्तं वर्तते। दधात्यत्र किं प्रदत्तं वर्तते? तथा दधात्यत्र तदहं दर्शयामि, तिष्ठतु। हा, धा दधात्यत्र एवं दत्तं वर्तते। सम्यक्। प्रकृते तत्र दधा इत्यत्र धा इत्यत्र एषः वर्तते एवं नाम स्वरितचिह्नम् एवं खलु। एकक्षणं गतम् उदाहरणं किमासीत् अस्माकं? दधासि। दधासि। हा,
उदात्तादनुदात्तस्य स्वरितः अत्र तु स्वरितविधानम् उदात्तादनुदात्तस्य स्वरितेन अस्तु इदानीं दधात्यत्र महोदय तत्र काशिकायाः या तत्र प्रतिः अस्ति तत्र अष्टाध्यायी.com मध्ये आमाम् तत्र इत्यस्य कृते अधः रेखा दत्ता अस्ति तत्र इत्यस्य उपरि रेखा दत्ता अस्ति। एकक्षणं कुत्र भवति अत्र वा हा आमाम्। हा आम्। ददात्यत्र इत्यत्र न ततः पूर्वमपि किञ्चित् लिखितवान् एषः पश्यन्तु मा हि स्म दधात् इति हा अस्तु एतत्तु अ, तदस्ति खलु नमाङ्योगे अडाटौ न स्तः अतः एतद् अददात् इति वत् लङ्लकारः अस्ति अदधात् इति अतः अडागमः न भवति एतदपि एकम् उदाहरणमस्ति किञ्च दधात्यत्र इत्यपि एकम् उदाहरणमस्ति हा तर्हि अत्र धा इति अनुदात्तः दृश्यते त्र इति स्वरितः दृश्यते तर्हि पश्यतु किम् उक्तम् अविद्यमाने उदात्ते लसारुधातुके परतः तर्हि प्रकृते दधाति दधात्यत्र लसारुधातुकं किमस्ति ति यस्य यण् जातः वर्तते अत्र इति शब्दे परतः यण् इति जातः वर्तते हम्म। सम्यक् एषः च ति अस्मात् पूर्वम् अभ्यस्तसंज्ञकं किमस्ति दधा इति अस्ति हम्म। अत्र विद्यमानः ति यः अस्ति सः ति आम्। उदात्तः वर्तते आम् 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 अतः एव आम्। अविद्यमाने उदात्ते नाम उदात्तः परतः नापेक्षितः इति आम्। कारणतः प्रकृते किन्न भवति आद्युदात्तता न भवति यच्च अनुदात्ते च इत्यनेन विधीयते एवं खलु तत्र आद्यः दकारस्तु उदात्तः एव दृश्यते आद्यः दकारः तु उदात्तः एव दृश्यमानः वर्तते इत्यपि अस्ति एकक्षणं पश्यामि इतोपि चिन्तयामि अनुदात्तः इति अनुदात्ते इति बहुव्रीहिनिर्देशः लोपयणादेशार्थः नाम लोपः यणादेशः अस्तु एकवारं न्यासकारं पश्यामः अविद्यमानम् उदात्त तस्मिन् उदात्तं किमर्थं पौर्णिमशत्यारो लोपेणादेशयोः कृतयोः अपि आद्युदात्तत्वं यथा स्यात् तथा वा मा हि स्मा दधात् दधात्यत्र इति स्म शब्दस्य प्रयोगस्मोत्र लङ् यथा स्यात् अत्र यदि शास्त्रीयस्य निर्देशः नाम शास्त्रीयं यदनुदात्तं वर्तते नीचैरनुदात्तः आम्। निर्देशः स्यात् इतश्च इति ईकारलोपे कृते यणादेशे च उदात्तं न स्यात् शास्त्रीयस्य अनुदात्तस्य अभावात् बहुव्रीहिनिर्देशे च अत्रापि भवति उदात्तस्य इह अविद्यमानत्वात् इति तत्र अन्तिमं वाक्यं नावगतं महोदय तत्र इतश्च इत्यत्र यदुक्तम् हम्म। एकवारं किञ्चित् आ, विवरणम्। इतश्च इति इकारलोपे कृते कुत्र आम्। अत्र चर्चा चलति एषा दधात् आम् अवगतं महोदय। सम्यक् अत्र अत्र इतश्च इत्यनेन इकारस्य लोपः जातः लकारलोपे कृते यणादेशे यणादेशे च यणादेशे च इति चर्चा चलति अत्र द्वितीये उदाहरणे आम्। सम्यक् देशे च उदात्तं न स्यात् नाम उदात्तता न स्यात् उदात्तता च अपेक्षिता इति वदति वा आम् उक्तम् आसीत् तत्र शास्त्रीयनिर्देशे उदात्तता न भवति परन्तु यदि वयं तत्र बहुव्रीहिनिर्देशः इति स्वीकुर्मः तदा तु तत्र उदात्तता सिद्ध्यति इत्येव सिद्धान्तः ननु। इति तदेव तदेव स एव सिद्धान्तः च उदात्तं न स्यात् शास्त्रीयस्य अनुदात्तस्य अभावात् इति अस्ति
अत्र कथं शास्त्रीयस्य अनुदातस्य अभावः अस्ति? अ, नाम शास्त्रीयस्य अनुदात्तस्य सूत्रे अभावात्। सूत्रे अस्तु। कुत्र अनुदात्ते च नाम सूत्रे अनुदात्तः इति शास्त्रीयः अनुदात्तः न गृहीतः। इतः इत्यतः भवति इति। आम्, अवगतम् अवगतम्। आम्, नीचैरनुदात्तः इति शास्त्रीयः अनुदात्तः वर्तते। आमाम् अवगतं महोदय। अविद्यमानः उदात्तः यस्य सः अनुदात्तः इति अशास्त्रीयः अनुदात्तः नाम समासेन लब्धः अनुदात्तशब्दः इति अस्ति। आम्, अवगतम् अवगतं महोदय। सम्यक् सम्यक्, तर्हि अत्र इतोपि सूक्ष्मं चिन्तनं कर्तुं शक्यते। समाधानानि तु सन्ति। अतः तदेव कौमुद्यां क्वचित् अत्र दृश्यते, परन्तु अत्र सः पाठः न दृश्यमानः अस्ति, अतः काशिकातः प्रत्युदाहरणविचारः कर्तुं शक्यते इति अस्ति। सम्यक् मान्यः तर्हि। आम्, महोदय, हा, एकः संशयः। आम्। हा, भवती वदति वा? न सायं। न न, मम समाप्तं मम हा, समाप्तं। अस्तु। तर्हि पूर्वसूत्रे दधान इत्यस्मिन् अपि चितः इत्यनेन यत् प्राप्तं हम्म। तेन किं प्रबाध्य तत्र अनुदात्तः विहितः किल, न इत्यस्य। पूर्वसूत्रं नाम चितः इति सूत्रम् उक्तं किल भवता। अभ्यस्तानामादिः इत्यत्र उच्यते वा? हा हा, चितः इति सूत्रेण। हा, दधान इति चितः इत्यनेन अन्तोदात्तता प्राप्ता। हा, अन्तो उदात्तः प्राप्तः तत् तं प्रबाद्य अनेन सूत्रेण अनुदात्तः भवति इति हम्म। समीचीनं किल। सत्यं सत्यं। परन्तु पुनः अनुदात्ते च इति किमर्थम् अत्र समानरीत्या तत्र सि इत्यस्यापि अनुदात्तः अभवत् किल। तदेव एकं सूत्रं करोति चेत् तत् सम्यक् भवति किल। दधाना इत्यस्यापि अन्तः अनुदात्तः जातः, सि इत्यस्यापि अन्ते अनुदात्तः जातः। प्रायः मम प्रश्नः न, सम्यक् सम्, अस्ति। सम्यक् सम्यक् अस्ति। अस्ति वा? सम्यक् एकेन अस्ति। सूत्रेण साधयितुं शक्नुमः किल तदेव, तत्र। परन्तु अस्य प्रत्युदाहरणे प्रयोजनमस्ति उदात्ते च इत्यस्य। ओ, अस्तु अस्तु, तथा अतः तत्र अस्तु। हा, अपि च तत्र अनिट् हजादौ इति उक्तम्, अविद्यमान उदात्तः इति। ओके, अस्तु, तत्र हा, भेदः अस्ति। अस्तु अस्तु। हम्म, समीचीनं महोदय। अस्तु। तर्हि अद्य पर्याप्तं वा किं वदन्ति? आम्, अस्तु महोदय। महोदय, अस्तु, विलम्बः जातः। अस्तु अस्तु। श्वः मास्तु किल, श्वः परश्वः मिलामः। आ, एकक्षणं, मङ्गलानन्तरं चर्चां कुर्मः। मङ्गलमादौ। अस्तु महोदय। ॐ श्रौत्रार्हन्ति चणैर्गुणैर्हर्षितरहृतिम् तोष्टूयमानोऽप्यगुणो विभ्रविजयते तराणि पूर्वार्धे कथितास्तु पञ्चमाध्यायवर्तिनः प्रत्यय। प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिरात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकृतृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। एवञ्च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य स्वरधातुस्वरप्रकरणस्य द्वितीयः पाठः अस्माकं क्रमे सम्पन्नतां गतः। अग्रिमं सूत्रमादाय अग्रिमकक्षायां पुनः उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः मान्यः।